श्री लक्ष्मी नृसिंहाष्टोत्तरशतनामस्तोत्रम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्। गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हठन्तम् रूप्यन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तम् क्रन्दन्तं घोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तम् वीक्षन्तं घूर्णयन्तं करनिकरशतैर्दिव्यसिंहं नमामि। नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवस्तम्भजश्चोग्र।